श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 28 सर्गः। निहतं दूषणं दृष्ट्वा रणे त्रिशिरसा सह खरस्याप्यभवत्रासः दृष्ट्वा रामस्य विक्रमम्। स दृष्ट्वा राक्षसं सैन्यम् अविषह्यं महाबलः हतमेकेन रामेण त्रिशिरो दूषणावपि। तद्बलं हतभूयिष्ठं विमनाः प्रेक्ष्य राक्षसः आससादखरो रामं नमुचिर्वासवं यथा। विकृष्य बलवच्चापं नाराचान् रक्तभोजनान् खरश्चिक्षेपरामाय क्रुद्धान् आसीविषानिव। ज्यां विधून्वन्सु बहुशः शिक्षयास्त्राणि दर्शयन् चकारसमरे मार्गान् शरैरथगतः खरः। स सर्वाश्च दिशो बाणैः प्रदिशश्च महारथः पूरयामास तं दृष्ट्वा रामोऽपि सुमहद्धनुः। ससायकैर्दुर्विषहैः सस्फुलिङ्गैरिवाग्निभिः नभश्चकाराविवरं पर्जन्य इव वृष्टिभिः। तद्बभूवसितैर्बाणैः खररामविसर्जितैः पर्याकाशमनाकाशं सर्वतः शरसङ्कुलम्। शरजालावृतः सूर्यः न तदा स्म प्रकाशते अन्योन्यवधसंरम्भात् उभयोः सम्प्रयुध्यतोः। ततो नाळीकनाराचैः तीक्ष्णाग्रैश्च विकर्णिभिः आजघानखरो रामं स्तोत्रैरिव महाद्विपम्। तं रथस्थं धनुष्पाणिं राक्षसं पर्यवस्थितं ददृशुः सर्वभूतानि पाशहस्तमिवान्तकम्। हन्तारं सर्वसैन्यस्य पौरुषे पर्यवस्थितं परिश्रान्तं महासत्वं मेने रामं खरस्तदा। तं सिंहमिव विक्रान्तं सिंहविक्रान्तगामिनं दृष्ट्वा नोद्विजते रामः सिंहः क्षुद्रमृगं यथा। ततः सूर्यनिकासेन रथेन महता खरः आससादरणे रामं पतंग इव पावकम्। ततोऽस्य सशरं चापं मुष्टिदेशे महात्मनः खरश्चिच्छेदरामस्य दर्शयन् पाणिलाघवम्। स पुनस्त्वपरान् सप्त शरानादाय वर्मणि निजघानखरः क्रुद्धः शक्राशनिसमप्रभान्। ततः तत्
प्रहतं बाणैः खरमुक्तैः सुपर्वभिः पपातकवचं भूमौ रामस्यादित्यवर्चसः। ततः शरसहस्रेण रामम् अप्रतिमौजसम् अर्दयित्वा महानादम् ननादसमरे खरः। सशरैरर्पितः क्रुद्धः सर्वगात्रेषु राघवः रराजसमरे रामः विधूमोऽग्निरिवज्ज्वलन्। ततो गम्भीरनिर्ह्रादम् रामः शत्रुनिबर्हणः चकारान्ताय सरिपोः सज्जमन्यत्महद्धनुः। सुमहद्वैष्णवं यत्तत् अतिसृष्टं महर्षिणा वरं तद्धनुरुद्यम्य खरं समभिधावत। ततः कनकपुङ्खैस्तु शरैः सन्नतपर्वभिः बिभेद रामः संक्रुद्धः खरस्य समरे ध्वजम्। सदर्शनीयो बहुधा विकीर्णः काञ्चनध्वजः जगामधरणीं सूर्यः देवतानामिवाग्नया। तं चतुर्भिः खरः क्रुद्धः रामं गात्रेषु मार्गणैः विव्याध युधि मर्मग्नः मातङ्गमिव तोमरैः। स रामो बहुभिर्बाणैः खरकार्मुकनिःसृतैः विद्धो रुधिरसिक्ताङ्गः बभूवरुषितो भृशम्। स धनुर्धन्विनां श्रेष्ठः प्रगृह्य परमाहवे मुमोच परमेश्वासः षट्शरान् अभिलक्षितान्। शिरस्येकेन बाणेन द्वाभ्यां बाह्वोरधार्दयत् त्रिभिः चन्द्रार्धवक्त्रैश्च वक्षस्यभिजघानः। ततः पश्चान्महातेजाः नाराचान् भास्करोपमान् जिघांशूराक्षसं क्रुद्धः त्रयोदश समाददे। ततोऽस्य युगमेकेन चतुर्भिश्चतुरो हयान् षष्ठेन तु शिरः संख्ये खरस्य रथसारथेः। त्रिभिः त्रिवेणुं बलवान् द्वाभ्यामक्षं महाबलः द्वादशेन तु बाणेन खरस्य सशरं धनुः। छित्त्वा वज्रनिकासेन राघवः प्रहसन्निव त्रयोदशेनेन्द्रसमः बिभेद समरे खरम्। प्रभग्नधन्वा विरधः हताश्वो हतसारथिः गदापाणिरवप्लुत्य तस्थौ भूमौ खरस्तदा। तत्कर्म रामस्य महारथस्य समेत्य देवाश्च महर्षयश्च अपूजयन् प्राञ्जलयः प्रहृष्टाः तदा विमानाग्रगताः समेताः। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 28 सर्गः।